किमर्थम् अन्धकारे उपविशति? विद्युत् नास्ति अत्र। एवम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयं तद्धितप्रकरणे शेषे सूत्रं पठितवन्तः। तत्र शेषप्रकरणे राष्ट्रावारपारात् घकौ इति सूत्रमपि अभवत्, ग्रामात् यखञौ इति सूत्रमपि अभवत्। तदनन्तरम् अग्रिमं सूत्रमपि वयं पठितवन्तः। तर्हि तत्र कुत्रचित् वयं स्थगितवन्तः ह्यः। तेन कारणेन इतः वयम् अद्य आरम्भं कुर्मः। कत्र्यादिभ्यो ठकञ् इति सूत्रमुक्तं। कत्र्यादिगणपठित शब्देभ्यः किं भवति इत्युक्तं तत्र जातः, तत्र भवः इत्याद्यर्थे तत्र ठकञ् इति प्रत्ययः भवति इति उक्तं। तत्र जातः तत्र भवः इत्यर्थे ठकञ् इति प्रत्ययः भवति इति उक्तं। तर्हि तत्र जातादिः कात्रेयकः इति उक्तं। तर्हि तत्र कत्रि इति शब्दः मूलशब्दः, तत्र कत्रि इति मूलशब्दः। तत्र कत्रि इति शब्दात् किं भवति? कत्रि इत्यस्य विवरणम् उक्तं। कुत्सिताः त्रयः इति कत्रयः। तत्र जातादित्यस्य मूलशब्दः कत्रि इति शब्दः। कत्रि इति शब्दात् ठकञ् इति प्रत्ययः। तर्हि तत्र ठकञ् इत्यत्र ञकारः इत् भवति। तदनन्तरं ठकारस्य एय आदेशः भवति। तर्हि कत्रि एय अक इति जातं। यस्य इति च इति सूत्रेण तत्र इकारलोपः। तर्हि कत्र एय अक इति जातं। कत्रेयक इति नित्तस्ति इति कृत्वा आदिवृद्धि भवति चेत् कात्रेयक इति शब्दः भवति। कात्रेयक, तस्मात् सुप्रत्ययरूपे विसर्गे कात्रेयकः इति शब्दः इति तस्य शब्दस्य विवरणम् उक्तं। तदनन्तरं पुनः नागरेयकः इति शब्दः। नागरेयकः इति शब्दे तत्र नगरे जातः एकवचनं चेत् नगरे जातः एकवचनमस्ति। नगरे जातः इत्यर्थे नगरशब्दात् ठकञ् प्रत्ययः। नगरशब्दोऽपि अस्मिन् गणे पठितः शब्दः। नगरशब्दात् नगरे जातः अथवा नगरे भवः इत्यर्थे नगर ठकञ्। तत्रापि पुनः एय एवं पुनः सर्वं समानमस्ति। नगर एय अक नगरेयक आदिवृद्धि नागरेयक इति। आदिवृद्धि भवति चेत् नागरेयक इति भवति। नागरेयकः इति सुप्रत्ययरूपे विसर्गे नागरेयकः इति शब्दः भवति तत्र। तदनन्तरम् अग्रे तत्र एका अनुवृत्तिः अस्ति। तत्र एवं वदति ग्रामादिति अनुवृत्तेः, अर्थात् पूर्वसूत्रात् यदि ग्रामादिति शब्दस्य अनुवृत्तिमपि वयम् अत्र कुर्मः तर्हि तत्र स्वरितप्रतिज्ञा अस्ति इति वदति पूर्वसूत्रे। यत्र स्वरितप्रतिज्ञा भवति, स्वरितत्वेन उच्यते, तस्य अनुवृत्तिः भवितुम् अर्हति। तद् वयं ज्ञातवन्तः। क्वचित् एकदेशोऽपि अनुवर्तते इति एका परिभाषा अस्ति। सा परिभाषा एतद् निर्दिशति।
तर्हि स्वरितप्रतिज्ञा अर्थात् सूत्रे यत्र स्वरितत्वेन उच्यते तर्हि तत्र अनुवृत्तिः भवितुमर्हति। तर्हि एवं ग्रामादिति अनुवृत्तमस्ति तत्र अनुवृत्तिः भवति इति वदति। तस्मादेव ग्रामादित्यनुवर्तेः इति स्वरितत्वादिति भावः। तथा च ग्रामशब्दादपि ठङञपि लभ्यते इत्यर्थः। तेन अयं लाभः ग्रामशब्दादपि ठगञ् प्रत्ययः भवति। अत्र उक्तमस्ति अनुवृत्तेः इति स्वरितत्वादिति भावः। तथा च ग्रामशब्दात् ठगञपि प्राप्यते इत्यर्थः, लभ्यते इत्यर्थः। तेन ग्रामशब्दादपि ठगञ् प्रत्ययः भवति। ग्रामशब्दादपि ठगञ् प्रत्ययः भवति चेत् कथं रूपं भवति? तत्र ग्राम ठगञ् पुनः ग्रामाट्ठ इति स्थाने तत्र एय आदेशः ग्राम एय अक ग्रामेयक इति शब्दः भवति। ग्रामेयक इति शब्दः भवति। ग्रामे भवः, ग्रामे जातः इत्याद्यर्थे ग्रामेयक इति शब्दः भवति। ग्रामेयक। ग्रामेयक। अग्रिमं सूत्रं कुल कुक्षि ग्रीवाभ्यः श्वास्य अलङ्कारेषु इति सूत्रम्। कुल कुक्षि ग्रीवाभ्यः श्वास्य अलङ्कारेषु इति सूत्रम्। कुल कुक्षि ग्रीवा इति शब्दत्रयम्। कुल कुक्षि ग्रीवा इति शब्दत्रयम्। अस्मिन् सूत्रे पूर्वसूत्रात् ठगञ् इति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषाम् अधिकारः एतेषां सूत्रम्। तर्हि कुल कुक्षि ग्रीवाभ्यः किं भवति? श्वास्य अलङ्कारेषु इति। श्वा इति श्वा, असि असि इति खड्गः, असि अनन्तरम् अलङ्कारः, अलङ्कारविशेषः। यदा शरीरे धार्यमाणाः मालादिकाः हारादिकाः अलङ्काराः, तद् अलङ्कारः। एतेषु अर्थेषु किं भवति इति? एतेषु अभिधेयेषु तत्र जातादि अर्थे तत्र किं भवति? तस्मिन् अर्थे तत्र ठगञ् प्रत्ययः भवति इति सूत्रार्थः। कुलशब्दात् कुले, यदा कुले भवः श्वा, तत्र कौलेयकः इति यः कुले यस्य कस्यापि कुलमस्ति तत्र एकः कुतः अस्ति, श्वः अस्ति, शुनकः अस्ति, सः कौलेयकः। एवं कुक्षि इति अस्ति। कुक्षि इत्यस्य कः अर्थः? कुक्षि इति यत् किं वदामः, यत्र खड्गं स्थापयति तस्य नाम कुक्षि इति। यदा खड्गः स्थापयति खलु तस्य एकः आवरणं भवति। तत्र कुक्षौ यः किं वदामः, कुक्षे अथवा कोशे भवः इति, कुक्षे अथवा कोशे भवः इति तत्र तस्मिन् अर्थे खड्गः इत्यर्थे किं भवति? द्वितीयः शब्दः कौक्षेयकः इति एकमस्ति। पुनः किमस्ति? तृतीयमस्ति ग्रीवे भवः इत्यर्थे ग्रैवेयकः इति शब्दः भवति। ग्रैवेयकः अलङ्कारः इत्यर्थः भवति। एवम् एकैकं शब्दं वयं पुनः पश्यामः। तर्हि प्रथमः शब्दः अस्ति
तर्हि सूत्रार्थः स्पष्टः। सूत्रार्थः अस्ति कुल कुक्षि तथा ग्रीवा शब्देभ्यः यथासंख्यं श्वा असि अलंकार अभिधेयेषु तत्र जादादिषु अर्थेषु ठकञ् प्रत्ययः स्यात् इति। कुलात् शुनि कुक्षेः असौ ग्रीवायाः अलंकारे ठकञ् इत्यर्थः इति मनोरमा। कुलात् शुनि कुलात् शुनि कुलात् शुनि कुक्षेः असौ ग्रीवायाः अलंकारे ठगञ् प्रत्ययः ठगञ् इत्यर्थः इति उक्तं। तत्र ठगञ् इत्यर्थः। ठगञ् इत्यर्थः। तर्हि प्रथमः शब्दः कौलेयकः। कौलेयकः तत्र किमस्ति? कुलशब्दः। कुलशब्दाद् कुले भवः इत्यर्थे कुलशब्दाद् ठगञ् प्रत्ययः। ठगञ् प्रत्ययस्य ञकारः इत्थ। ठकारस्य पुनः पूर्वोक्तवत् एय आदेशः एयक एयक ठकारस्य स्थाने ए आदेशः भवति एयक कुल एयक आदिवृद्धि कौलेयक कौलेय कुल इति अस्ति यस्य इति च इति अकारलोपः तु भवत्येव तदहं उक्तवान् उक्तवान् परन्तु जानन्ति भवन्तः कुलशब्दाद् लकार उत्तरवर्ति अकारस्य लोपः भवति। तर्हि कौलेयकः कौलेयकः सुप्रत्यये रुत्वे विसर्गे कौलेयकः इति रूपं भवति। कौलेयकः इति रूपं भवति। इति एतस्मिन् अर्थे कौलेयकः। अन्येषु कुले भवः इत्यर्थे कौलः इति भवति। कौलः यदा केवलं कुले भवः श्वा इत्यर्थे कौलेयकः इति शब्दः। केवलं कुले भवः अन्यत् किञ्चित् अन्यः कश्चन तर्हि कौलः इति रूपं भवति। तत्र अण् प्रत्ययान्तः भवति। तत्र शेषे इति अण् भवति। तत्र भवः इति अण् प्रत्ययः भवति। यदि कुलशब्दात् अण् प्रत्ययः भवति चेत् कौलः इति भवति। कुलशब्दात् अण् प्रत्ययः भवति चेत् कुल अ आदिवृद्धि कौ कौल अ यस्य च इति अकारलोपः कौल अ कौल कौलः इति भवति। तदेव तत्र उक्तं कौलो अन्यः। कौलो अन्यः इति सामान्यार्थे कुले भवः इति सामान्यार्थे श्वा इत्यर्थः यत्र नास्ति तत्र तु कौलः। श्वा इति अर्थः अस्ति तर्हि कौलेयकः इति शब्दः भवति। कौलेयकः कौलेयकः कौक्षेयकः इति अपरः शब्दः। कौक्षेयकः कौक्षेयको नाम कौक्ष कुक्षि कुक्षि नाम कोशः यत्र यत्र गड्गं स्थापयति। यदा गड्गं स्थापयितुम् एकम् आवरणं भवति तस्य नाम अस्ति कुक्षि अथवा कोशः। तर्हि तस्मिन् तत्र भवः इत्यर्थे तत्र भवः असिः खड्गः इत्यर्थे तत्र किं भवति? कुक्षि शब्दात् कुक्षौ भवः इत्यर्थे कुक्षौ अथवा कोशे कुक्षौ अथवा कोशे भवः खड्गः इत्यर्थे कः शब्दः? कौक्षेयकः इति शब्दः। कौक्षेयकः कुक्षि इत्यस्य उदरम् इत्यपि अर्थः अस्ति। कुक्षि कुक्षि इत्यस्य तद्भिन्नः अर्थः। अत्र कौक्षेयकः कुक्षौ भवः इति कुक्षि शब्दात् ठगञ् प्रत्ययः। कुक्षि शब्दात् ठगञ् प्रत्ययः। कुक्षि ठगञ् कुक्षि ठगञ् तत्र नित् अस्ति ठग अन्य सर्वं समानं। कुक्षि शब्दस्य इकारस्य लोपः कौक्ष कौक्ष एयक कौक्षेयक कौक्ष एयक कौक्षेयक कौक्षेयक
कौक्षेयकः इति रूपं भवति। कौक्षेयक इति। यदि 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 खड्गः इति अर्थः नास्ति तर्हि कौक्षः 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 इति भवति। कौक्षः कौक्षः कुक्षि कुक्षि शब्दात् अण् प्रत्ययः भवति। अण् प्रत्ययः भवति आदिवृद्धिः भवति कौक्ष अ कौक्ष कौक्षः इति भवति। अपरः शब्दः ग्रीवा शब्दः। ग्रीवा शब्दात् अलङ्कारार्थे ग्रैवेयकः इति शब्दः। ग्रैवेयकः ग्रीवासु भवः। ग्रीवा इत्युक्ते कण्ठप्रदेशः। ग्रीवा ग्रीवा कण्ठप्रदेशः। कण्ठे यद् आभरणं धरति अलङ्कारः धरति कण्ठे तद् ग्रैवेयकः। ग्रैवेयकः कण्ठाभरणम् इत्यर्थः। कण्ठाभरणम् इत्यर्थः। कण्ठाभरणं भवति। ग्रैवेयकः इति शब्दः। ग्रीवा इति शब्दात् ठकञ् प्रत्ययः। ग्रीवासु भवः अलङ्कारः। ग्रीवासु भवः अलङ्कारः इत्यर्थे ग्रीवा शब्दात् ठकञ् प्रत्ययः। ठकञ् प्रत्ययः। ग्रीवा ठकञ् ठकारस्य संज्ञालोपः ठकारस्य आदेशः ञकारस्य संज्ञालोपः एवं पूर्वोक्तप्रकारेण ग्रीवा इत्यस्य आकारलोपः ग्रीवा एयक ग्रीव एयक ग्रीवेयक पुनः आदिवृद्धि ग्रैवेयक सुप्रत्यय विसर्गे ग्रैवेयकः। ग्रैवेयको अलङ्कारः। ग्रैवेयकः नाम अलङ्कारः। पुनः तत्र किमस्ति अलङ्कारः अभवत्। तदनन्तरं पुनः ग्रैवो अन्यः। ग्रैवो अन्यः ग्रैवः अन्यः। क्षम्यतां मम एकनिमेषः। चिन्ता नास्ति भवन्तः अग्रे गच्छन्तु अहं पश्यामि वदामि। ग्रैवः अन्यः इत्युक्ते सामान्यार्थे ग्रैव शब्दः भवति। अस्तु अग्रिमः शब्दः अग्रिमं सूत्रं प्रति गच्छामः। इदानीं सूत्रसङ्ख्या एकनिमेषः। नद्यादिभ्यो ढक्। नद्यादिभ्यो ढक् एवं बहुत्र समान इव सूत्राणि दृश्येत। अत्र वस्तुतः एषा एतदस्ति एवं समस्या। नद्यादिभ्यो ढक् इति नदी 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 इति आरभ्य इदानीं तृतीयं सूत्रमस्ति। इतः पूर्वमपि एवं सूत्राणि आगतानि सन्ति। नद्यादिभ्यः नद्यादि तत्र पुनः गणः नद्यादिभ्यः ढक् इति भवति। नद्यादिभ्यः ढक् इति तत्र पुनः कश्चन गणः नद्यादिगणः नदी मही वाराणसी श्रावस्ती कौशाम्बी वनकौशाम्बी काशपरी काशभारी खादिरी पूर्वनगरी पाठा माया शाल्वा दार्वा सेतकी इति गणः। अस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः किं भवति ठक् प्रत्ययः भवति इत्यर्थः। ठक् प्रत्ययः भवति इत्यर्थः। नद्यादिभ्यो ढक् तत्र भवः इत्यर्थे। तत्र किमस्ति नदी शब्दः तत्र नद्यादिभ्यः शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषां सर्वेषां तत्र किं भवति अधिकारः भवति। तर्हि
नद्यन्त नदी शब्दात् सूत्रार्थः तु स्पष्टः नद्यादिभ्यः गणे नद्यादिपठितगणशब्देभ्यः तत्र जातः इत्यादि अर्थेषु किं भवति ठक् प्रत्ययः स्यात् इति सूत्रार्थः सूत्रार्थः कथमस्ति पुनरेकवारं नद्यादिगणपठितशब्देभ्यः तत्र जातः इत्यादि अर्थेषु ठक् प्रत्ययः स्यात् इति अत्र नद्यादि नादेयम् इति शब्दः नादेयम् इति शब्दः नादेयम् इत्युक्ते नद्यां भवः इत्यर्थे नदी शब्दात् ठप् प्रत्ययः ठक् प्रत्ययस्य ककारस्य संज्ञालोपः ठक् प्रत्ययस्य स्थाने एय आदेशः नदी एय इति स्थिते यस्य इति च इति इकारलोपः नद एय नदेय आदिवृद्धि किति च इति सूत्रेण आदिवृद्धि तर्हि नादेय इति शब्दः भवति नादेय नद्यां भवम् नद्यां यत्किमपि जायते तस्य नादेयम् इति शब्दः नादेयम् इत्युक्ते नद्यां जातः इति अर्थः तत्र पुनः अपरमस्ति माहेयम् इत्युक्ते मही इति शब्दः मही भूमिः मही इत्युक्ते मही भूमिः महीपालः महीसुरः महीपालः इत्यादि शब्दाः प्रसिद्धाः मही इत्युक्ते भूमि इत्यर्थः मही भूमिः तस्यां जाताति इत्यर्थः तस्यां भवः तस्यां जातः इत्यर्थे तत्र मही शब्दात् ठक् प्रत्ययः भवति ठक् प्रत्ययस्य पुनः एवमेव प्रक्रिया मही ठक् मही एय यस्य च इकारलोपः मह एय आदिवृद्धि माह एय माहेय पूर्वोक्त प्रकारेण ठक् प्रत्ययस्य एय आदेशः यस्य च इति इकारलोपः किति च इति आदिवृद्धि तर्हि माह एय माहेय सुप्रत्ययमादेशे पूर्वरूपे माहेयम् इति रूपं भवति माहेयम् वाराणसेयम् इति अपरम् उदाहरणं वाराणसेयम् इति वाराणसी इति शब्दः वाराणस्यां जातम् अथवा वाराणस्यां भवम् इत्यर्थे वाराणस्यां जातं वा वाराणस्यां भवम् इत्यर्थे वाराणसी इति शब्दात् किं भवति वाराणसी इति शब्दात् ठक् प्रत्ययः एयादेशः वाराणसी एय यस्य इति च इति कारलोपः वाराणस एय वाराणसेय सुप्रत्ययमादेशे पूर्वरूपे वाराणसेयम् इति रूपं भवति वाराणसेयम् इत्युक्ते वाराणस्यां भवम् इति वाराणस्यां भवम् तर्हि मह्यां भवम् अभवत् वाराणस्यां भवम् अभवत् अग्रिमं सूत्रं दक्षिणा पश्चात् पुरसस्त्यक् इति सूत्रम् दक्षिणा पश्चात् पुरसस्त्यक् दक्षिणा पश्चात् पुरसः त्यक् त्यक् प्रत्ययः विधीयते विधेयांशः अस्ति त्यक् प्रत्ययः त्यक् त्यक् प्रत्ययः विधेयांशः
तेक् प्रत्ययः विधेयांशः तत्र पश्यतु के शब्दाः भवन्ति इति पश्यामः तत्र शेषे तत्र विशेषतया कोऽपि अनुवृत्तिः नास्ति अधिकारः अस्ति शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः तदनन्तरं पुनः के शब्दाः सन्ति तत्र दक्षिणा इति शब्दः पश्चात् इति शब्दः पुरसः इति दक्षिणा पश्चात् पुरस् एतेभ्यः शब्देभ्यः दक्षिणा पश्चात् पुरस् दक्षिणा इत्याजन्तम् अव्ययम् इति अस्ति दक्षिणा शब्दस्य विवरणम् उक्तं दक्षिणा इति दक्षिणाच् इति अस्ति दक्षिणा इति आजन्तम् अव्ययम् इति अस्ति आजन्तम् अव्ययम् तर्हि तत्र दक्षिणा इति शब्दः दिग्वाचकशब्दः अस्ति दक्षिणे भवः इति दक्षिणा भवः इति दक्षिण अव्ययमस्ति खलु दक्षिणा भवः इति पुनः पश्चात् भवः इति पश्चात् इति पश्चिम इति अर्थे पश्चात् इति शब्दः तदनन्तरं पूर्वः इत्यर्थे पुरस् इति शब्दः तत्र अस्ति पुरः भवः इति तर्हि एकैकं शब्दं वयं पश्यामः तत्र अव्ययसाहचर्यात् आजन्तं गृह्यते इति भावः तर अन्य दक्षिणा इति स्त्रीलिङ्गशब्दः आकारान्त स्त्रीलिङ्गशब्दः अपि अस्ति दक्षिणा इति परन्तु अत्र पश्चात् अनन्तरं पुरस् इति द्वयोः अव्यययोः साहचर्यात् अत्र दक्षिणाशब्दोऽपि अत्र अव्ययशब्दः ग्रहीतव्यः इत्यर्थः कारणम् अन्य पश्यतु तत्र अव्ययसाहचर्यात् आजन्तमिति भावः इति अर्थात् उक्तेषु शब्देषु शब्दद्वयं पश्चात् पुरस् इति अव्ययम् इति कृत्वा तेषां तयोः अव्ययोः साहचर्यात् दक्षिणाशब्दोऽपि अव्यय दक्षिणाशब्दः स्वीकरणीयः इति अर्थः आकारान्त स्त्रीलिङ्ग दक्षिणाशब्दः अपि अस्ति यदा वयं दक्षिणां दद्मः दक्षिणा इति पूजानन्तरं दक्षिणा इत्यादिकं भवति खलु गुरुदक्षिणा इत्यादिकं सा दक्षिणाशब्दः भिन्नः अत्र दक्षिणाच् इति आचन्तम् अव्ययमस्ति तर्हि तस्य तदेव तत्र विशिष्य विशेषेण आचार्यः तत्र प्रतिपादितवान् किम् इति आचन्तम् अव्ययम् इति तर्हि प्रथमः शब्दः यदा दक्षिणाभवः दक्षिणदेशे जातः सः दाक्षिणात्यः दक्षिणाशब्दः दक्षिणाभवः इति वक्तव्यम् अन्यथा दक्षिणादेशे भवः इत्यर्थे दक्षिणाशब्दात् त्यक् इति प्रत्ययः त्यक् ककारस्य इत्संज्ञालोपः भवति चेत् दक्षिणात्य दक्षिणात्य इति शब्दः दक्षिणात्य आदिवृद्धि दाक्षिणात्य इति शब्दः भवति तत्र आकारलोपः तु न भवति भसज्ञाभावेन पूर्वमुक्तम् दाक्षिणात्य पुनः अपरः शब्दः अस्ति पश्यतु पश्चाद्भवः इत्यर्थे पश्चिमः एतत् सर्व पश्चिमः इति वेस्टर्न् इति वयं इंग्लिश भाषायां वदामः तस्मिन् अर्थे पाश्चात्यः इति शब्दस्य प्रयोगः भवति पाश्चात्यः तस्य विपरीतमस्ति पौरस्त्यः पूर्वदेशे पश्चिमदेशे जातः पाश्चात्यः पूर्वदेशे जातः पौरस्त्यः इति तेषु अर्थेषु एतस्य प्रयोगः एतस्य
सूत्रस्य अर्थम् उक्तवान् वा अहं न स्मरामि। दक्षिणा बालमनोरमायाम् अस्ति, दक्षिणा पश्चात् पुरस् येभ्यः अव्ययेभ्यः जाताद्यर्थेषु त्यक् प्रत्ययः स्यात् इति सूत्रार्थः। तद् भवन्तः अहं पूर्वं न उक्तवान्, कदाचित् स्पष्टमस्ति इति कृत्वा न उक्तवान्। तथापि भवन्तः पश्यन्तु बालमनोरमायां दक्षिणा पश्चात् पुरस् येभ्यः अव्ययेभ्यः जाताद्यर्थेषु त्यक् प्रत्ययः स्यात् इत्यर्थः। त्यक् प्रत्ययः स्यात् इत्यर्थः। पश्चात् इति शब्दः, पश्चात् शब्दात् त्यक्, पश्चात् इत्यस्मात् त्यक्, पश्चात् शब्दात् त्यक् भवति। पश्चात् त्य, पश्चात्य आदिवृद्धि, आदिवृद्धि, पाश्चात्य इति शब्दः भवति। पाश्चात्य सुप्रत्यये ऋत्वे विसर्गे पाश्चात्यः इति रूपं भवति। पाश्चात्यः इति रूपं भवति। एवमेव पुरस् इति शब्दात् पौरस्त्यः, पुरस् इति शब्दः, पुरस् इति शब्दः पुरः भवः, पूर्वदेशे भवः इत्यर्थे। पुरः भवः अथवा पूर्वदेशे भवः इत्यर्थे पुरः, पुरस् इति शब्दात्, पुरस् इति शब्दात् भवः जातः। एतत् सर्वं पुरस् इति शब्दात् त्यक् प्रत्ययः, पुरस् त्यक्, पुरस् त्यक्। तत्र तत्र आदिवृद्धि पौरस् त्यक्, पौरस्, पौरस्त्य इति भवति। पौरस्त्य, पौरस्त्य। पौरस्त्य इति शब्दः भवति। सुप्रत्यये ऋत्वे विसर्गे पौरस्त्यः इति रूपं भवति। पौरस्त्यः। कापिष्याष्ठक् इति अग्रिमं सूत्रं। कापिष्याष्ठक्, ष्फक् इति प्रत्ययः। भिन्न भिन्न प्रत्ययाः भवन्ति, अहम् आदौ एव उक्तवान्। ष्फक् इति प्रत्ययः। षकारः इत् भवति, ककारः इत् भवति, अवशिष्यते फकारः। फकारस्य किं भवति? कः आदेशः भवति? आयन आदेशः भवति। फकारस्य आयनेयीनीयः इति आयन आदेशः भवति। तत्र पश्यतु, कापिष्याष्ठक् इति सूत्रं। कापिष्याष्ठक् अधिकारसूत्राणि पूर्ववत् शेषे तद्धिताः ज्ञाप्रातिपदिकाद प्रत्ययः परश्च इति। तत्र कापिष्याः फक् इति ष्फक् इति छेदः, पदच्छेदः, द्विपदं सूत्रं। कापिष्याः ष्फक् इति पदच्छेदः। कापिशी शब्दात् ष्फक् स्यात् इत्यर्थः, तत्र भवः इत्यर्थे। कापिशी शब्दात् तत्र भवः इत्यर्थे, तत्र भवः इत्यर्थे किं भवति? तत्र किं भवति? कापिशी शब्दात् तत्र भवः इत्यर्थे कः प्रत्ययः भवति? ष्फक् प्रत्ययः भवति। कापिशी नाम देशविशेषः। कापिशी इत्युक्ते किमस्ति? कापिशी नाम देशविशेषः। देशस्य नाम अस्ति कापिशी। कापिशी इति शब्दः अस्ति, कापिशी। कपिशा इति नगरी अस्ति, कपिशा। काबूल्, काबूल् अफ्गानिस्तान् मध्ये काबूल् इति प्रदेशः। काबूल् इति प्रदेशस्य पार्श्वे, काबूल् इति प्रदेशात् नातिदूरे किमस्ति? तत्र कपिशा इति प्रदेशः। कपिशा, कपिशा तस्यैव नगरी, तस्य नाम अस्ति कापिशी इति। तत्र मधु शहत् बहु प्रसिद्धम् अस्ति।
ततः यद् मधु आगच्छति तस्य नाम किं भवति? कापिशायनम् इति भवति। कापिशायनं मधु इति। तदेव तत्र अथवा कापिशायनी द्राक्षा, तत्र द्राक्षा भवति, प्रसिद्धमस्ति। तर्हि ततः कापिशायनप्रान्तः अस्ति। कापिशायनप्रान्तस्य राजधानी अस्ति कापिशी इति। यदा भवन्तः पठितवन्तः हिन्दुकुश इति पर्वताः भवन्ति, तस्य प्रदेशः एषः, तस्मिन् पार्श्वे अस्ति। तर्हि तत्र कपिशा इति वदति।